श्रीचन्द्रकवचं समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधि चक्षुषि चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवत्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतरापतिः पातु ऋगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्रीचन्द्रकवचं समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधि चक्षुषि चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवत्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतरापतिः पातु ऋगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्रीचन्द्रकवचं समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधि चक्षुषि चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवत्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतरापतिः पातु ऋगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्।
श्रीचन्द्रकवचं समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधि चक्षुषि चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवत्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतरापतिः पातु ऋगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् श्रीचन्द्रकवचं समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधि चक्षुषि चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवत्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतरापतिः पातु ऋगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् श्रीचन्द्रकवचं समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधि चक्षुषि चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवत्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतरापतिः पातु ऋगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्
चन्द्रकवचं समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधि चक्षुषि चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवत्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतरापतिः पातु ऋगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् श्रीचन्द्रकवचं समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधि चक्षुषि चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवत्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतरापतिः पातु ऋगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् श्रीचन्द्रकवचं समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधि चक्षुषि चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवत्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतरापतिः पातु ऋगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् श्री
चन्द्रकवचं समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधि चक्षुषि चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवत्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतरापतिः पातु मृगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् श्रीचन्द्रकवचं समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधि चक्षुषि चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवत्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतरापतिः पातु मृगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् श्रीचन्द्रकवचं सम्पूर्णं श्रीचन्द्र अर्पणम् अस्तु।